गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो धास्योश्वानो विन्देयं पुरुषानहं यशुजः प्रियतो भूत्वा जुहुयादाद्यमन्वहं श्रियः पञ्चदशः सञ्जा श्रीकामः शततं जपेत् या ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे